नमस्ते प्रिय प्रेक्षकः। अत श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः कर्मसन्न्यासयोगमिति पंचम अध्यायात् समुद्धृतः सप्तमः श्लोकः अहमत्र पठामि। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। अथ श्लोकस्य पदच्छेदः। योगयुक्तः विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन् अपि न लिप्यते। अनन्तरं श्लोकस्य अन्वयः। योगयुक्तः विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन् अपि न लिप्यते। पुनः श्लोकस्य सारांशश्च। मनेन्द्रियाणि जितः कर्मयोगात् चित्तशुद्धिं प्राप्तः सर्वप्राणिनाम् आत्मानं स्वात्मानं च एकीभूतः कर्मकृदपि कर्मणा न बध्यते। इति श्लोकस्य सारांशः। धन्यवादः।